जपाकुसुमसङ्काशम् काश्यतेयम् महाद्युतिम् तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् दधिशङ्खतुषाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनम् सोमम् शम्भो मुकुटभूषणम् धरणीगर्भसम्भूतम् विद्युत्कान्तिसमप्रभम् कुमारो शक्तिहस्तम् तम् मङ्गलम् प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामम् रूपेण प्रतिमम् बुधम् सौम्यगुणोपेतम् तम् बुधम् प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारम् भार्गवं प्रणमाम्यहम् नीलाञ्चनसमाभासौ रविपुत्रौ यमाग्रजौ छायामार्तण्डसम्भूतौ तं नमामि शनैश्वरम् अर्धकायौ महावीर्यौ चन्द्रादित्यविमर्दनौ सिंहिका गर्भसम्भूतौ तं राहु प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रौ रौद्रात्मकं घोरौ तं केतुं प्रणमाम्यहम् तं केतुं प्रणमाम्यहम्.